इयं संवार्ता कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य मासविशिष्टं वार्तापत्रम्। नोहेम्बर मासस्य संवार्तायाः प्रथमप्रसारणे सर्वेभ्यः हार्दं स्वागतम्। प्रवाचिका रेणुका बोकारे। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन नागपुरस्थया सुविख्यात संशोधन संस्थया निरी इत्यनया सह संयुक्त तत्त्वावधाने अशिष्ट जलशुद्धीकरणस्य तथा च मलजलाश्रितस्य उर्वरकस्य निर्मितेः प्रकल्पः स्थापितः। सद्यः एव अस्य प्रकल्पस्य उद्घाटनं सम्पद्यत। भारत सर्वकारस्य ज्ञान भारत अभियानान्तर्गतं संस्कृति मन्त्रालयेन कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयाय ज्ञान भारत कुलक केन्द्रम् इति गौरवः प्रदत्तः। विश्वविद्यालय पक्षतः कुलसचिवः डॉक्टर रोशन अलोने महोदयः संस्कृतिमन्त्रिणः श्री गजेन्द्रसिंह शेखावत वर्यस्य उपस्थितौ अस्य सामञ्जस्यपत्रं स्वीकृतवान्। वन्दे मातरम् इति गीतस्य सार्धशततम जयन्त्युत्सवः रामटेकस्थे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये राष्ट्रगीतस्य सामूहिक गायनं कृत्वा आचरितः। माननीय राज्यपालवर्यस्य प्रधानसचिवः श्री प्रशान्त नार्नवरे महोदयः सद्यः एव विश्वविद्यालयं समागतः। तदा तस्य गुरुकुलस्य आचार्यैः छात्रैश्च सह परिचर्चा समभवत्। विश्वविद्यालयस्य अधिष्ठात्री प्रोफेसर ललिता चन्द्रात्रे कुलसचिवः डॉक्टर अलोने च तस्य स्वागतम् अकुर्वाताम्। विश्वविद्यालयस्य सर्वेषु शैक्षणिकपरिसरेषु तथा च राशियो माध्यमेन संविधानदिनम् उपलक्ष्य संविधानस्य उद्देशिकायाः सामूहिकपठनम् अभवत्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये अदानी इंडोलॉजी कॉन्क्लेव इत्यस्य अन्तर्गतः प्रश्नमञ्जुषा कार्यक्रमः आयोजितः। भारतसर्वकारस्य भारतीय ज्ञान परम्परा विभागेन अयम् उपक्रमः प्रायोजितः आसीत्। विश्वविद्यालयस्य व्याकरणविभागस्य छात्रः अथर्वः भारद्वाजः उत्तमाङ्कैः महाराष्ट्रस्य राज्यप्राध्यापकपात्रतापरीक्षाम् उदतरत्। छन्दसाम् अलङ्काराणां च अध्ययनेन छात्राः स्वतन्त्रतया काव्यनिर्माणं कर्तुं समर्थाः भविष्यन्ति इति प्रतिपादनम् आचार्य कविता होले वर्या संस्कृतभाषा तथा साहित्यविभागेन आयोजितायाः 21 दिवसीयायाः छन्दोलङ्कारविषयिण्याः व्यावसायिकप्रशिक्षणकार्यशालायाः समापनप्रसङ्गे अकरोत्। वेदांग ज्योतिष विभागः तथा च प्राचीन भारतीय विज्ञान तथा मानव्यशास्त्र संकायः इत्यनयोः संयुक्त तत्त्वावधाने उपयोजित रत्नशास्त्रम् इति विषयम् अधिकृत्य 21 दिवसीया कार्यशाला आयोजिता। राष्ट्रीय पुस्तकन्यासेन आयोजितायां ग्रन्थप्रदर्शिन्यां विश्वविद्यालयस्य प्रकाशनविभागेन सञ्चालकस्य आचार्य कृष्णकुमार पाण्डेय वर्यस्य मार्गदर्शने पुस्तकविक्रयकक्षः स्थापितः आसीत्। अनेके मान्यवराः अभ्यासकाः वाचकाश्च तत्र गत्वा पुस्तकानां क्रयणम् अकुर्वन्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य शारीरिक शिक्षण तथा क्रीडा विभागेन अन्तर्महाविद्यालयीन क्रीडास्पर्धाः आयोजिताः आसन्। 50 महाविद्यालयेभ्यः 12 शताधिकाः छात्राः अत्र सहभागिनः अभवन्। वार्ता समाप्ता। शुभदिनम्।